मेरे चैनल पर आप सभी का फिर से स्वागत है। आज शनिवार है। शनिवार को हम शनि देव की पूजा अर्चना करते हैं। प्रिय भक्तों, यदि आप शनिदेव की कुदृष्टि से बचना चाहते हैं और उनकी कृपा आप पर हमेशा बनी रहे ऐसा चाहते हैं, तो आपको शनिदेव के इस दिव्य मंत्र का शनिवार के दिन 108 बार जाप करना है। आप देखेंगे कि आपके ऊपर शनिदेव की कृपा हमेशा बनी रहेगी और आपके ऊपर कभी शनि नहीं लगेगा। ये शनिदेव का बहुत ही दिव्य मंत्र है। तो चलिए जानते हैं शनिदेव भगवान का वो शक्तिशाली दिव्य मंत्र। उससे पहले यदि आपने मेरी इस वीडियो को लाइक नहीं किया तो लाइक कर दे और चैनल पर नए हैं तो चैनल को जल्दी से जल्दी सब्सक्राइब कर दें। प्रिय भक्तों, इस बात का खास ध्यान रखें कि मंत्र का जाप सच्चे मन से करें व पूर्ण करें, तभी आपको इसका लाभ मिलेगा। मंत्र। ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। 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 ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्।